ओम श्रौत्रार्हन्ति क्षणैर्पुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्या पञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र भुवादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र सप्तमः पाठः गतपाठः प्रवृत्तः। अस्मिन् सप्तमे पाठे तत्र वयम् आदौ तावत् सूत्रं पठितवन्तः। प्रहासे च मन्योपपदे मन्यतेरुत्तम एकवच्च इति। अस्य सूत्रस्य तत्र अर्थः अस्माभिः दृष्टः। मन्यधातुः उपपदं यस्य धातोः तस्मिन् प्रकृतिभूते सति मध्यमः स्यात् परिहासे गम्यमाने इति। मन्यतेः तु उत्तमः स्यात् स च एकार्थस्य वाचकः स्यात्। तर्हि एतेन सूत्रेण पश्यन्तु, मध्यमपुरुषस्यापि विधानम् उक्तम् अस्य सूत्रस्य प्रथमवाक्येन, द्वितीयवाक्येन उत्तमपुरुषस्यापि विधानम् उक्तम्। एहि मन्ये ओदनं भोक्ष्यसे भुक्तः सह अतिथिभिः इति जामातरं प्रति अथवा यं कमपि प्रति उपहासदृष्ट्या परिहासदृष्ट्या उक्तं वाक्यं चाटुचणकमिव उक्तं वाक्यं किञ्चन भवति, तच्च उदाहरणत्वेन मूले एव अग्रे स्पष्टीभविष्यति। तत्र अस्माभिः पुनः इदं सूत्रं स्मर्तव्यं वर्तते। अस्य च अर्थस्य कथनं कर्तव्यं वर्तते, तत्सर्वम् अनुपदमेव वक्ष्यते इत्युक्तमेव। ततः सूत्रं पठितम् अस्माभिः अस्मद्युत्तमः इति। तस्य अर्थः दृष्टः, तथा भूते अस्मदि उत्तमः स्यात् इति। तथा भूते नाम अर्थात् तिङ्वाच्यकारकवाचिनि प्रयुज्यमाने अप्रयुज्यमाने च इत्यर्थः। अहं पचामि पचामि इति उभयथा अपि पचधातोः मध्यमपुरुषस्य प्रयोगः अथवा उत्पत्तिः भवितुम् अर्हति। अस्मच्छब्दस्य प्रयोगः क्रियेत अथवा नापि क्रियेत तर्हि प्रथमः धातुः भूधातुः अस्माभिः आरब्धः। तत्र च कर्तृविवक्षायां भूति इति स्थितिः अपि मूले एव तत्र दर्शिता। नैव, ततः पूर्वं शेषे प्रथमः इत्यपि खलु अस्माभिः सूत्रं दृष्टम्। उक्तात् अन्यः शेषः अर्थात् मध्यमोत्तमयोः अविषये प्रथमः स्यात् अर्थात् प्रथमः पुरुषः भवति इति तत्र अर्थः अस्माभिः दृष्टः। भूसत्तायाम् इति तत्र धातुः स्वीकृतः कर्तृविवक्षायां भूति इति स्थिते अर्थात् लःकर्मणि च अभावे च कर्मकेभ्यः इत्यनेन कर्तृविवक्षायां प्रयोगस्तु विवक्षाधीनः भवति। एवं किल, कर्तृविवक्षा वा कर्मणः विवक्षा वा
भावविवक्षा वा। परन्तु कर्मणि प्रयोगः अकर्मकेभ्यः धातुभ्यः तत्र न सम्भवति। तदर्थं धातोः सकर्मकत्वमपेक्षितं भवति। तदस्माभिः लः कर्मणि इत्यत्र श्रुतमेव। अग्रे अग्रे च इतोपि तद्विषये बहु किमपि ज्ञेयं वर्तते। तदनन्तरं तिंशित् सार्वधातुकम् इति सूत्रं पठितं। तत्र सार्वधातुकसंज्ञां निमित्तीकृत्य अथवा सार्वधातुकसंज्ञकं निमित्तीकृत्य कार्याणि कर्तव्यानि वर्तन्ते इति कृत्वा किन्नाम सार्वधातुकम् इति अत्र बोधितं। तिङ्प्रत्ययाः शितश्च तत्रापि धात्वधिकारोक्ताः ये भवन्ति तेषां सार्वधातुकम् इति संज्ञा भवति इति। ततः अग्रे सूत्रमस्माभिः पठितं कर्तरि शपु इति। नैव तत्तु पठनीयमस्ति। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। तिंशित् धातोः इत्यधिकृतं तदाह धात्वधिकारोक्ताः इति। तेन हरीन् इत्यत्र शसः सार्वधातुकत्वं न, अन्यथा तिंशित् सार्वधातुकम् इति शसः सार्वधातुकत्वात् सार्वधातुकमपि तिङित्वे घेरङति इति गुणः स्यात्। अनिष्टं रूपं हरीन् इत्यत्र लभ्येत। गुणे सति हरे अस् अयादेशः हरयस्तस्मात् झस्सो नः पुंसि हरयन् नैव तस्मात् झसो इत्यस्य प्रवृत्तिः न स्यात्। यतोहि तत्तु कृतसवर्णदीर्घादेव प्रवर्तते। हरयः इत्येव अनिष्टं रूपं किमपि तत्र स्यात्। एवं खलु। यदि धात्वधिकारात् बहिः विद्यमानानां शिदादीनामपि सार्वधातुकसंज्ञा स्यात् तर्हि इति एतावान् विषयः अस्माभिः तत्र गतपाठे पठितः। अधुना अग्रे वयं पठामः। गतपाठः सप्तमः पाठः सम्पन्नः भुवादिप्रकरणस्य। अधुना भुवादिप्रकरणस्य अष्टमः पाठः अस्माकं क्रमे तत्र भवति आरब्धः। तत्र सूत्रम् अग्रे पठनीयं वर्तते। सूत्रं वर्तते एवं कर्तरि शपु इति। सूत्रे द्वे पदे स्तः। कर्तरि इत्येकं, शपु इति च अपरम्। कर्तरि इति तत्र सप्तमी विभक्तेः एकवचनस्य पदं भवति। यस्य च रूपसिद्धिः शब्दाधिकारप्रकरणे अस्माभिः कृता, अर्थात् ऋकारान्तशब्दानां सिद्धिः। कर्तृ इति ऋकारान्तः शब्दः भवति, तस्य सप्तम्यन्तम् इदं च पदं भवति। शपु इति प्रथमान्तम् अस्ति इत्युक्तमेव। सम्यक्। ततः तत्र किं किम् अनुवर्तते इति द्रष्टव्यमस्ति। व्याख्याता कथयति सार्वधातुके यक् इत्यस्मात् सार्वधातुक इत्यनुवर्तते। एवं किल। धातोरेकाचो हलादेः क्रियासमविहारे यङ्
इत्यस्मात् धातोः इत्यनुवर्तते। तदाह कर्तृर्थ इत्यादिना मूले पश्यन्तु। कर्तृर्थे सार्वधातुके परे धातोः शपु स्यात् इति। एवं खलु। तादृशः सार्वधातुकसंज्ञकः प्रत्ययः परतः स्यात् यः कर्तृर्थे विहितः स्यात्। अस्माभिः कर्तृविवक्षायाम् अत्र सार्वधातुकसंज्ञकः प्रत्ययः तिप् इति विहितः वर्तते। एवं खलु इत्यस्ति। अतः अत्र धातोः शप् इति स्यात्, अयमपि प्रत्ययः एव। व्याख्याता कथयति, अधुना विकरणविषये कथयन्नस्ति। तिङि परे धातोः विहितानां प्रत्ययानां शबादीनां विकरणसंज्ञा प्राचीनाचार्यसिद्धा इति। एवं खलु। तिङ् यदा परतः भवति तद् धातोः विहिताः ये भवन्ति प्रत्ययाः, शबादयः अपि प्रत्ययाः सन्ति। तेषां विकरणसंज्ञा, नाम अयं विकरणप्रत्ययो भवति, सा संज्ञा आचार्येण नोक्ता वर्तते। नाम विकरणसंज्ञाविधानम् अस्मदाचार्येण नोक्तम् अथवा न कृतं वर्तते, परन्तु प्राचीनैः आचार्यैः एतादृशप्रत्ययस्य यः धातोः तिङः च मध्ये आगत्य तिष्ठति, तिङि परतः धातोः यस्य विधानं भवति तस्य विकरणम् इति नाम भवति। तच्च अत्रापि वयं पाणिनीयशास्त्रे अपि व्यवहरामः। एवं खलु। किञ्च पश्यन्तु, प्रथमः लकारः एषः पठ्यमानः वर्तते लट् लकारः। अयं लकारः सार्वधातुकलकारः वर्तते। कुतः? यतोहि अस्य स्थाने यः आदेशः विहितः वर्तते सः आदेशः सार्वधातुकसंज्ञां भजते। एवं किल। अतः यत्र लादेशः सार्वधातुकसंज्ञकः वर्तते यस्मिन् लकारे, सः लकारः सार्वधातुकलकारः। अग्रे वयं लादेशानाम् आर्धधातुकसंज्ञां पठिष्यामः। तर्हि सः लकारः आर्धधातुकलकारः इत्युच्यते। सम्यक्। तद् भूधातोः पठनसन्दर्भे एव वयं लृङ् लकारम् अन्तिमं यत् पठिष्यामः तावत् पर्यन्तं पठद्भिः अस्माभिः सर्वेषां लकाराणाम् अयमपि परिचयः प्राप्तः भविष्यति यत् आम्, एते लकाराः सार्वधातुकलकाराः वर्तन्ते, एते च लकाराः आर्धधातुकलकाराः वर्तन्ते इति। समीचीनं। ततः अग्रे कथयति। शपाविताविति व्याख्याता इङ्गितं करोति। मूले उक्तं शपावितौ, नाम शपु इत्यत्र यः शकारः वर्तते तस्य इतसंज्ञा भवति, पकारः यः वर्तते तस्यापि इतसंज्ञा भवति, तत्र अकारः एव अवशिष्टो भवति। तर्हि तत्र कथयति, शकारपकारौ, मूले उक्तं खलु शपावितौ, तत्र व्याख्यानं करोति। शकारपकारौ लशक्वतद्धिते इति हलन्त्यम् इति च संज्ञकौ इति च इत्संज्ञकौ इति अर्थः। अनयोः क्रमशः आभ्यां सूत्राभ्याम् इत्संज्ञा अस्माभिः तत्र ज्ञेया। एवं किल। कथयति, ततश्च
शपिशकारपकारयोः लोपे अकारमात्रं शिष्यते इत्यर्थः। सम्यक् एवमस्ति। तर्हि अयं यः शप् इति विहितः खलु, सः शपु अपि किं सार्वधातुकसंज्ञः न वा? धातोः विहितः वर्तते, शिदपि अस्ति, अतः तस्यापि सार्वधातुकसंज्ञा सम्पन्ना भवति। यस्मिन् परतः अयं विहितः सोऽपि सार्वधातुकसंज्ञकः। कः? तिप् अथवा तिङ्। अयं स्वयमपि षिद् वर्तते इति कृत्वा अस्यापि सार्वधातुकसंज्ञा तत्र भवत्येव, तिङ्क्षित् सार्वधातुकं धातोः विहितः वर्तते, अतः एवं किल। तत्र धात्वधिकारोक्ताः इत्युक्तम्। धातोः अधिकारे अयं शप् अस्ति वा इति चेत् तत्र धातोरेकाचो हलादेः क्रियासंविहारे इति उक्तमेव। परन्तु द्वितीयः धातोः अधिकारः यः वर्तते, धातोः तत्रोपपदं सप्तमीस्थं कृदतिं, तत्र तु अस्य अन्तर्भावो न भवति, यतोहि तस्य तु आरम्भः अग्रे भवति, नवतितमात् सूत्रात् अनन्तरम्। एवं किल। तर्हि तिङ्क्षित् सार्वधातुकम् इत्यत्र धात्वधिकारोक्ताः इति यदुक्तं, तर्हि तेन द्वयोः अपि तत्र धातोः इति अधिकारयोः ग्रहणं कर्तव्यं वा, अथवा कस्यचन एकस्य एव इति चेत् तिङादयः ये वर्तन्ते ते तु द्वितीयः धातोः अधिकारः यः वर्तते तस्मिन् अधिकारे अन्तर्भवन्ति। एवं किल। अतः विशेषनिर्देशाभावात् प्रकृते वयं तत्र द्वयोः अपि धातोः इति अधिकारयोः सद्यः ग्रहणं कुर्मः। तत्र यदि कश्चन विशेषः तादृशः अग्रे आगच्छेत् तर्हि तं विशेषं वयं पश्चादेव द्रक्ष्यामः, सद्यः भवतु। एवं किल। यतोहि कर्तरिषप् द्वितीयधातोः अधिकारेण अन्तर्भवति, अतः इदं चर्च्यते। तर्हि सद्यः शप् इत्यस्यापि सार्वधातुकसंज्ञा भवतु, तिङ्क्षित् सार्वधातुकम् इत्यनेन, यतोहि धातोः विहितः वर्तते, भवतु। अग्रे कथयति, ततश्च शपि शकारपकारे रूपे अकारमात्रं शिष्यते इत्यर्थः। अस्तु, भू अति इति स्थिते एषा स्थितिः लब्धा। तदनन्तरं कथयति, सूत्रं वर्तते सार्वधातुकार्थधातुकयोः इति। सूत्रे एकमेव पदं वर्तते, सप्तमी विभक्तिः, द्विवचनञ्च अत्र भवति। सार्वधातुकञ्च आर्धधातुकञ्च सार्वधातुकार्धधातुके तयोः सार्वधातुकार्धधातुकयोः इत्येवम् अत्र विग्रहः ज्ञेयः, इतरेतरयोगद्वन्द्वः च अत्र समासो भवति। व्याख्याता कथयति, इको गुणवृद्धिः इति परिभाषया इकः इति उपस्थितेन अङ्गस्य इत्यधिकृतं विशेष्यते।
कुतः इको गुणवृद्धिः इति परिभाषा अत्र उपस्थिता इति चेत् अत्र गुणशब्दम् उच्चार्य गुणविधानमुच्यमानं वर्तते। तर्हि भवन्तः वदेयुः, भोः सूत्रे तु गुणशब्दः एव न दृश्यते, कथमेवमुच्यते इति चेत् मिदेर्गुणः इति पूर्वं सूत्रं भवति, तस्मात् तस्य अनुवर्तनं भवति। एवं खलु। अतः ततः गुणः इत्यस्य अनुवर्तनं भवति। अतः गुणः भवतु, सार्वधातुकार्धातुकयोः परतः गुणः भवतु। कस्य भवतु इति आकाङ्क्षायाम् इको गुणवृद्धिः इति या परिभाषा अस्माभिः पूर्वं पठिता, सा परिभाषा अत्र उपस्थिता भवति। एवं खलु। तदेव उच्यते इको गुणवृद्धिः परिभाषया इकः इति उपस्थितेन अङ्गस्य इति अधिकृतं विशेष्यते। अङ्गाधिकारे अपि इदं सूत्रं वर्तते। समीचीनं। तदन्तविधिः भवति। अतः इगन्तस्य अङ्गस्य एवम् अर्थः लभ्यते। कथयति मिदेर्गुणः इत्यस्मात् गुणः इत्यनुवर्तते। तदाह अनयोः इत्यादिना सूत्रार्थः अवलोक्यताम्। अनयोः परयोः, कयोः परयोः, सार्वधातुकार्धधातुकयोः परयोः, नाम सार्वधातुकसंज्ञकः यदा परतः भवति तदा आर्धधातुकः आर्धधातुकसंज्ञकश्च यदा परतः भवति तदा आर्धधातुकसंज्ञकः तु अस्माभिः अग्रे पठिष्यते। इगन्तस्य अङ्गस्य गुणः स्यात्। इगन्तं यदङ्गं वर्तते तस्य गुणः भवति। इगन्तं यदङ्गं वर्तते तत्रापि गुणः कस्य? इकः एव खलु। यतोहि इको गुणवृद्धिः इति परिभाषा अत्र आगत्य तत्र नियमनं करोति। सा च परिभाषाप्रकरणे अस्माभिः पठिता वर्तते। एवं किल। कथयति तथा च ऊकारस्य गुणः ओकारः, अर्थात् भू अति इत्यवस्थायाम्। एवं खलु। एतेन एषापि स्पष्टता जायते यत् शप् नैव शपं सत्यं शपं निमित्तीकृत्य एव खलु गुणः। यतोहि इगन्तात् अङ्गात् परतः प्रकृते शप् वर्तते। एवं खलु। अतः तत्र तस्य गुणः भवति। ऊकारस्य ओकारः आगच्छति। यद्यपि अस्माभिः तत्र विकरणसहितस्यापि विकरणविशिष्टस्यापि अङ्गसंज्ञार्थं तत्र यस्मात् प्रत्ययविधिस्तदादिग्रहणं यस्मात् प्रत्ययविधिस्तदा तदादिप्रत्ययेङ्गम् इति सूत्रे तदादिग्रहणं कृतं वर्तते इति तत्र उक्तम् अस्ति। परन्तु विकरणरहितस्य अपि अङ्गसंज्ञा न भवति इत्यपि नास्ति। विकरणसहितस्यापि अङ्गसंज्ञा भवति, विकरणरहितस्यापि अङ्गसंज्ञा भवति। एवं खलु। प्रकृते भू अति अथवा भूषपति इत्यत्र शपसहितः अपि नाम शप् इति विकरणसहितः भागः अपि अङ्गसंज्ञां भजते। शप् यस्मात् विहितः वर्तते तस्मै शपे अपि भू इत्यस्य अङ्गत्वं वर्तते। अतः इगन्तत्वम् अङ्गमत्र भू इति अस्ति। एवं खलु। तदेव तथा च ऊकारस्य गुणः ओकारः इत्युक्तम्।
का स्थितिः लब्धा? नाम शपं सार्वधातुकसंज्ञकं निमित्तीकृत्य अत्र ऊकारस्य ओकारः इति लब्धः। एतेन एषापि स्पष्टता जाता यत् अयं शप् सार्वधातुकसंज्ञकः अस्ति। तत्र द्वितीयः धातोः इति अधिकारः यः वर्तते तस्मिन् अधिकारे एव भाव्यम् इति नास्ति। प्रथमः यः धातोरेकाचो इत्यत्र यः धातोः इति अधिकारः यस्मिंश्च कर्तृशप् इति पठितं वर्तते तत्रापि विहितस्य शपः तत्र सार्वधातुकत्वम् अङ्गीकर्तव्यं भवत्येव। अन्यथा प्रकृते शप् यदि सार्वधातुकसंज्ञकः न स्यात् तर्हि शपः व्यवधानेन तिप्परकत्वाभावात् गुणः न स्यात्। सम्यक्। तर्हि उ इत्यस्य ओकारः गुणः स्थानसाम्यात् आन्तरदम्यात् स्थानेन्तरतमः इति परिभाषाबलात्। एवं किल? भो अति तद् अग्रे कथयति अवादेशः। मूले पश्यन्तु, अवादेशः व्याख्याता कथयति ओकारस्येति शेषः। ओ इत्यस्य स्थाने अव इति भवति। भ अव अति। तथा च परिनिष्ठितं रूपमाह भवति इति मूले निष्पन्नं यद् रूपं भवति तद् उक्तवान् भवति। इति सिद्धं भवति। तर्हि तिङन्तभागस्य प्रथमं क्रियापदम् अस्माभिः एतावता साधितं लट्लकारे। तदपि द्विवचने उक्तं पश्यन्तु किं भवतः इति। कथयति कर्तृद्वित्वविवक्षायां भूधातोः लटः तसादेशः शपि गुणे अवादेशे सकारस्य ऋत्वविसर्गौ इति भावः। एवं खलु? भू लस्य तसादेशः द्वित्वविवक्षायां भू तस् शप् भू तस् गुणः भो तस् अवादेशः भव तस् भवतस् सस्य ऋत्वविसर्गे सति भवतः इति रूपं तत्र सिद्धं भवति। एवं खलु? कथयति कर्तृबहुत्वविवक्षायाम्। इदानीं बहुवचने किम्? अपि च एतेषां रूपसिद्धिः वेलायां क्रियापदानां रूपसिद्धिः वेलायाम् एतावता यान्यानि विधानानि पूर्वं पठितानि तानि सर्वाणि स्मर्तव्यानि। एवं खलु? लकाराः अस्मिन् अर्थे भवन्ति। तत्र मध्यमपुरुषः प्रथमपुरुषः मध्यमपुरुषः उत्तमपुरुषसंज्ञाः भवन्ति। अत्र कस्य पुरुषस्य विवक्षा वर्तते तत्सर्वं स्मर्तव्यम्। अत्र कस्मिन् अर्थे नाम अत्र केन प्रथमपुरुषविधानं केन तिवादिनां विधानं तिवादयः कस्य स्थाने। अतः क्रमशः ये नियमाः एतावता पठिताः अस्माभिः ते नियमाः तत्र रूपसिद्धिवेलायाम् अपि अस्माभिः तत्र स्मर्तव्याः वक्तव्याः वा भवन्ति। एवं किल? अतः तत्र क्रमेण यदा वयं रूपसिद्धिं लिखामः वा वदामः वा तर्हि उक्ताः ये नियमाः अथवा यानि सूत्राणि तानि सर्वाणि अपि अस्माभिः तत्र प्रयोक्तव्यानि भवन्ति। अस्तु, अग्रे कथयति कर्तृबहुत्वविवक्षायां भूधातोः लटो झि इत्यादेशे नाम बहुत्वविवक्षा अस्ति। कर्तरिलकारः अत्र विहितः वर्तते। तत्र लट् आयाति वर्तमाने लट् इत्यनेन तस्य स्थाने तिप्तस्य इत्यनेन झि इति
लादेशः विधीयते। तर्हि भूझि इत्यादेशे कथयति शपि गुणे अवादेशे च कृते कर्तरिशप् भू अझि सार्वधातुकार्धधातुकयोः भो अझि एचो यवायावः भव अझि एवं खलु। तत्र सूत्रम् आरभ्यते। यतः प्रयोगः भवजि इति नापेक्षितः, प्रयोगः तु भवन्ति इति अस्ति अपेक्षितः। तर्हि सः च प्रयोगः कथं सिद्ध्येत्? तदर्थम् अग्रे अत्र विधानम् एकं नूतनम् उच्यमानं वर्तते। तत्र सूत्रं वर्तते। सूत्रं च इत्थं झोन्तः इति अस्ति। एवं किल। सूत्रे तत्र द्वे पदे स्तः झः इति एकम् अन्तः इति च अपरम्। पदच्छेदं व्याख्याता परिचाययन्नस्ति। झः अन्तः इति छेदः। झः इति षष्ठ्यन्तं, झ इति व्यञ्जनस्य षष्ठीविभक्तेः एकवचनान्तं भवति। किं झ इति कथयति। तर्हि द्वितीयं पदं किं वर्तते? अन्तः इति वर्तते। तत् प्रथमान्तं वर्तते। झ इति षष्ठ्यन्तम्, अन्तः इति प्रथमान्तं च भवति। कथयति आदेशे तकारात् अकारः उच्चारणार्थः। अन्तः इति अन्त इति अकारान्तस्य प्रथमा उच्यमाना अस्ति खलु अत्र झोन्तः इत्यनेन। तर्हि तत्रैव यः अकारः वर्तते, अन्त इत्यस्मिन् शब्दे यः अकारः वर्तते सः उच्चारणार्थकः वर्तते। तस्य अन्यत् प्रयोजनं नास्ति। एवं खलु। अन्त इति तकारान्तः एव अयम् आदेशः इति भावः। झः इत्यत्र तु केवलस्य झ इति व्यञ्जनस्य एव मूलप्रातिपदिकस्य षष्ठीविभक्तिः भवति इति स्मर्तव्यम्। अग्रे कथयति आयनेयिनीयः फडघजगान् प्रत्ययादीनाम् इति सूत्रात् प्रत्ययग्रहणम् अनुवर्तते। प्रत्ययस्य अत्र अनुवर्तनं भवति। प्रत्ययादीनाम् इति खलु तत्र उक्तम्। कथयति न तु आदिग्रहणमपि अस्वरितत्वात्। प्रत्ययादीनाम् इत्यस्मात् प्रत्यय इत्यस्य एव अनुवर्तनं भवति। तस्मिन्नेव समस्तपदे तत्र आदि इति शब्दः अपि यः श्रूयते तस्य अनुवर्तनं तु अत्र न भवति। कुतः? तत्र स्वरितत्वं नास्ति। अन्यथा स्वरितेनाधिकारः इति पठितनियमवशात् वा तस्य अनुवर्तनं भवति स्म। अतः एवं खलु। तत्र प्रत्यय इति शब्दे एव स्वरितत्वं स्यात्, अतः तस्य अनुवर्तनम् अत्र भवति। कथयति अनुवृत्तं प्रत्ययग्रहणम् अवयवषष्ठ्यन्तम् आश्रीयते। तत्र स्थानषष्ठी नास्ति, तत्र अवयवषष्ठी एव वर्तते। एवं किल। अतः तत्र प्रत्ययस्य यः अवयवः झकारः
तस्य स्थाने अन्त इति भवति इति सूत्रार्थः अस्माकं सविधे लप्स्यते, लब्धः च वर्तते। तदेव कथयन् अस्ति, तदाह प्रत्ययावयवस्येति इति। प्रत्ययावयवः यः झकारः, मूले पश्यन्तु, प्रत्ययावयवस्य झस्य अन्तादेशः स्यात्। प्रत्ययावयवस्य झस्य अन्तादेशो भवति, एवं किल। अतः का स्थितिः जाता अधुना? भव, यतोहि गुणः विहितः, तत्र ओकारः, तस्य अवादेशः जातः। भव झि इति स्थितौ स्मः। झि इत्यत्र यः झकारः, तस्य अन्त् इति आदेशः। तर्हि भव अ अन्त्, इकारः तु तथैव तिष्ठति। इकारेण सह किमपि कर्तव्यमिति तु नोक्तमेव। अतः भव अ अन्त् इ, भव अन्ति इति लभ्यते। सम्यक् कथयति, तदेव अग्रे व्याख्याता कथयति। झस्य झकारस्य इत्यर्थः अन्तादेशः स्यात्, अन्त इति अयम् आदेशः स्यात् इत्यर्थः। कथयति प्रत्ययावयवस्य इति किम्, एवं किल। ततः पूर्वं तत्र मूले रूपसिद्धिः या कृता वर्तते तां दृष्ट्वा एव आगच्छामः। तत्र उक्तं खलु अतो गुणे भवन्ति इति। नाम भव अन्ति, इदानीं सवर्णदीर्घः प्राप्तः भवति। सवर्णदीर्घः इति स्यात् तर्हि तु भवान्ति इति स्यात्, परन्तु तन्न भवति। अतो गुणे इत्यनेन सूत्रेण गुणः एव तत्र भवति। अतः भवन्ति इति रूपं तत्र सिद्धं भवति। एवं नु किल। अत्र व्याख्याता किञ्चित् कथयन् अस्ति, पश्यामः। कथयति प्रत्ययावयवस्य इति किम् इति किमर्थमुच्यते। नाम अवयवषष्ठिः एव कुतः झः इत्यत्र आश्रिता। नैव आयनयीनीयः इत्यतः प्रत्ययति यः स्वीकृतः, षष्ठ्यन्ततया अत्र यस्य अस्माभिः कथनं क्रियमाणं वर्तते, तत्र अवयवषष्ठी कुतः? नाम प्रत्ययस्य एव अवयवः भवतु इति कुतः उच्यते? उज्झिता। अत्र धात्ववयवस्य झकारस्य न भवति, उज्झ धातुः वर्तते, तस्मात् त्रिच प्रत्ययः इडागमः। उज्झ ईतृ, उज्झितृ, ततः प्रथमाविभक्तेः एकवचने उज्झिता इति रूपं सिद्धं भवति। अथवा लुट् लकारस्य अपि इदं क्रियापदं भवितुम् अर्हति, यथा भविता, तद् उज्झिता। यदि प्रत्ययावयवस्य इति नोच्येत तर्हि तत्र धात्ववयवभूतः यः झकारः, तस्य स्थाने अपि अन्तादेशः स्यात्, एवं खलु। तर्हि अत्रापि उज् अन्त् ता, अन्त ईता, उजन्ति ता, उज्जन्ति, उजन्तिता इति अनिष्टं रूपं स्यात्। अतः धातोः अवयवभूतः झकारः, तस्य स्थाने अयमन्तादेशः नास्ति, न भवति भोः, परन्तु प्रत्ययावयवभूतः यः झकारः, तस्य स्थाने एव अयमादेशः भवति इति भावः। सम्यक्। अग्रे कथयति, तदेव उक्तवान्, अत्र धात्ववयवस्य झकारस्य न भवति इति।
अग्रे कथयति। आदिग्रहणानुवृत्तौ तु शयान्तै इति न सिद्ध्यति। नाम प्रत्ययादीनां ततः आदिग्रहणम् अत्र नानुवर्तते इत्युक्तं खलु अस्वरितत्वात्। तर्हि तत्र यदि तस्य आदि इत्यस्यापि अनुवर्तनं स्यात् तर्हि शयान्तै इति प्रयोगः यः वर्तते लेटलकारस्य सः न सिद्ध्यति। लेटलकारे तत्र शीं शयने इति धातोः प्रथमपुरुषस्य बहुवचनान्तम् इदं रूपम्। आत्मनेपदी सः धातुः भवति, एवं खलु। अतः शी झ त आतान् झ आत्मनेपदपक्षे झ इति प्रत्ययः भवति, एवं किल। ततः आदौ रूपसिद्धिम् अत्र शृणुमः, पुनः अत्र आदिग्रहणानुवृत्तौ का अनिष्टता तामपि द्रक्ष्यामः, का अनापत्तिः तामपि द्रक्ष्यामः। अनापत्तिः नाम अप्राप्तिः। शी झ एवं किल। तत्र झस्य आडागमः भवति। लेटोडाटौ इति एकं सूत्रं पठिष्यते अस्माभिः वैदिकप्रक्रियायां। प्रत्ययस्य आडागमः अस्ति अत्र, तर्हि प्रत्ययस्य आदित्वेन आगत्य तिष्ठति। शी आ झ, झस्य अन्तादेशः। शी आ अन्त आ, आ अन्त अनयोः दीर्घः। शी आन्त धातोः गुणः शे आन्त। ततश्च अयादेशः शय आन्त, एवं किल। अत्र शयान्त इति जाते, तदनन्तरम् अन्ते यः अकारः वर्तते तस्य टितात्मनेपदानां टेरे इत्यनेन एत्वं शयान्ते। तदनन्तरं तत्र एकं सूत्रं वैदिकप्रक्रियायामेव पठिष्यते, आत ऐ इति। तेन लेटः यः तत्र नैव आत ऐ इत्यनेन तु आकारस्य ऐकारः विधीयते। अत्र तु अन्ते एत्वं यदि कुर्मः ततः एकारस्य ऐरूपेण खलु श्रवणम् अपेक्षितं। तत् कथं? तत्र वैदिकप्रक्रियायामेव सूत्रान्तरं पठिष्यते, वैतोऽन्यत्र इति। तेन सूत्रेण अत्र अस्य एकारस्य ऐकारादेशः अन्ते विद्यमानस्य भवति इति अहं चिन्तयामि। अस्तु, तर्हि शयान्तै इति रूपं सिद्धं लेटि। अत्र आदिग्रहणस्य अनुवर्तनं यदि स्यात् तर्हि प्रत्ययस्य आदिः यः वर्तते तस्य आदिः यः वर्तते कः? झकारः। तस्य एव झकारस्य तत्र अन्तादेशः स्यात्। अस्माभिः दृष्टं शयान्तै इत्यत्र झ प्रत्ययः यः वर्तते तत्र प्रत्ययस्य आदिः नास्ति झकारः। कुतः? लेटोडाटो इत्यनेन तस्य आडागमः विहितः। आडागमविधानानन्तरम् इदानीम् आकारादिः एषः प्रत्ययः वर्तते। यदागमास्तद्गुणीभूतास्तद्ग्रहणेन गृह्यन्ते इति कृत्वा यः आगमः अत्र विहितः सः तस्य एव अङ्गभूतः भवति, एवं खलु। अतः तत्र
अयम् आडागमकारणात् इदानीं प्रत्ययादिः जकारः न सम्पद्यते। प्रत्ययादिः इति यदि स्वीकृतः तर्हि प्रकृतिप्रत्ययादित्वाभावे सति झकारस्य अन्तादेशः न स्यात्। तथा चेत् अयं प्रयोगः शयान्तै इति न च सिद्ध्येत्। अतः एव तत्र प्रत्ययावयवस्य एतावदेव वक्तव्यं। प्रत्ययस्यापि आद्यवयवत्वेन सह स्यात् इति न वक्तव्यम्। अतः एव प्रकृते आडागमे सति न झ इति आकारादिः सम्पन्नः आडागमकारणात् यदि तर्हि अपि अत्र झकारस्य अन्तादेशः भवति। अयम् आगमकारणात् प्रत्ययमध्यस्थः यदि सम्पन्नः झकारः तदा अपि अस्य तत्र अन्तादेशः भवत्येव। एवं खलु। अतः तदेव अग्रे कथयन्नस्ति अन्तादेशात् प्रागेव अन्तरङ्गत्वात् लेटो डाटौ इति आटि। भवन्तः तत्र एतं पक्षम् अपि उपस्थापयेयुः। किं भोः, किमर्थम् आडागमम् आदौ करोति, आदौ अन्तादेशमेव करोतु इत्येतत् न तथा कथयति। अन्तादेशात् प्रागेव अन्तादेशात् पूर्वमेव अत्र अन्तरङ्गत्वात् लेटो डाटो इति आटि। नाम अन्तरङ्गशास्त्रं वर्तते, अन्तरङ्गत्वं वर्तते तस्य कस्य आडागमस्य। अतः अन्तरङ्गत्वात् परनित्यान्तरङ्गापवादानाम् इत्यादि नियमवशात् अन्तरङ्गम् आदौ अत्र प्रवर्तते। एवं खलु। अतः अन्तरङ्गत्वात् आटि प्रवृत्ते सति कथयति आटि कृते झकारस्य प्रत्ययादित्वाभावात्, नाम आटि कृते झकारस्य प्रत्ययादित्वाभावात् इति भाष्ये स्पष्टं पश्यन्तु। भाष्यस्य सिद्धान्तः अस्माभिः ज्ञातः। एवं रीत्या तत्र भाष्ये जोहन्तः इत्यत्र सूत्रे उक्तं वर्तते आदिग्रहणमत्र न कर्तव्यम् इति भावः। एवं किल। अग्रे उच्यते एवञ्च भवझि इत्यत्र झकारस्य अन्त इति आदेशे भव अन्ति इति स्थिते अतो गुणे सः विषयः अस्माभिः उक्तः, मूले यः उक्तः, व्याख्यात्र अधुना उच्यमानः वर्तते। इति द्वयोः अपि अकारयोः, द्वयोरकारयोः सवर्णदीर्घापवादे पररूपे कृते सवर्णदीर्घापवादभूतं पररूपमत्र प्रवर्तते। भवन्ति इति रूपम् इत्यर्थः। भवन्ति इत्यस्य रूपस्य सिद्धिः तत्र जायते। एवं खलु। इति एतावान् विशेषः अत्र भवति। अग्रे कथयति अन्तादेशे प्रथम अकारोच्चारणं तु यः आदेशः कृतः अन्त इति आदेशः तत्र अकारोच्चारणं प्रथमतया अकारः तत्र उच्चारितः। कथयति तत्तु नाम भवन्तः चिन्तयेयुः किमर्थं भोः अतो गुण इत्यादिकं पररूपं कृत्वा ततः भवन्ति इति रूपं साधनीयं। गौरवं खलु, प्रक्रियागौरवं खलु। अतः तत्र न्त इत्येव आदेशः भवतु। न त न्त भव न त इ भवन्ति सिद्धं। पूर्वम् अकारः विकरणे अस्त्येव, तथापि अन्त इत्यत्र अकारोच्चारणं कुतः तत् कथयति। भवन्ति नाम अन्तादेशे प्रथम अकारोच्चारणं तु नाम प्रथमतया तत्र अकारः यः उच्चारितः वर्तते तत्तु यथा द्वितीयः तु उच्चारणार्थकः वर्तते इत्युक्तं किल अन्त जो अन्तः इत्यत्र।
प्रथमः यः अकारः तस्य सः उच्चारणार्थकः नास्ति, तस्य प्रयोजनं नास्ति। कथयति प्रथमाकारोच्चारणं तु लुग्विकरणे द्विषन्ति इत्यादौ, यत्र लुक् विकरणप्रत्ययः भवति, एवं खलु। अधिप्रभृतिभ्यः शपः इत्यत्र खलु लुक् भवति इति अस्माभिः पठितं। लुक् नाम अदर्शनं। तर्हि तत्र यत्र लुग् भवति द्विषन्ति इत्यादिषु, कथयति द्विषन्ति इत्यादौ अकारश्रवणार्थं तत्र शप् न भवति। द्विष इति धातुः वर्तते, ततः अकारः यः श्रूयमाणः वर्तते क्रियापदे सः अन्तादेशस्य प्रथमः अकारः, अन्यथा द्विष्णति इति किमपि अनिष्टं रूपं भवति स्म। अतः सर्वं खल्विदं विचिन्त्य सूक्ष्मेक्षिकया सूत्रकारेण उपनिबद्धं वर्तते इत्युक्तम्। इति प्रथमः पुरुषः एतावता सम्पन्नः। प्रथमपुरुषस्य त्रिषु अपि वचनेषु अस्माभिः तत्र रूपाणि दृष्टानि। एवं किल। अग्रे कथयति भवसीति। कथयति व्याख्याता मध्यमपुरुषैकवचने सिपि शपि गुणे अवादेशे रूपम्, एवं खलु। भू सी लादेशः एषः खलु। तिप्तश्चीत्यनेन सिप् विधीयते। शपि अर्थात् कर्तरि शप्, गुणे अर्थात् सार्वधातुकारधातुकयोः, अवादेशे अर्थात् एचोयवायवः। भवसि इति रूपं सिद्धं भवति। भवति इत्यत्र तिप् प्रत्ययः आसीत्, अत्र सिप् प्रत्ययः अस्ति, एतावानेव भेदः। सम्यक्। भवथ इति मूले उक्तं खलु, भवथः। तत्र कथयति प्रथमपुरुषद्विवचने थसि नाम थस् प्रत्ययः भवति। थस् इति लादेशः भवति, नाम एते स्थानिपदभावेन एतेषामपि प्रत्ययत्वं भवति, परन्तु वस्तुतः एते लादेशाः सन्ति। मूलतः प्रत्ययः तु लट् भवति, लट् लिडादयः भवन्ति। कथयति प्रथमपुरुषद्विवचने थसि शपि गुणे अवादेशे ऋत्वविसर्गयोश्च रूपम्, एवं खलु। भवथस् इति आयाति, तत्र सकारस्य ऋत्वं तस्य विसर्गः, भवथः इति प्रयोगः सिद्धो भवति, एवं खलु। कथयति न विभक्तौ तु स्मः इति सस्य नेत्वं, यतोहि एतेषामपि विभक्तिसंज्ञा अस्ति खलु। यथा सुपां विभक्तिसंज्ञा वर्तते, तद्वत् विभक्तिश्च सुपः, तर्हि तिप्तस्थि इत्यादीनामपि विभक्तिसंज्ञा वर्तते। अतः विभक्तौ यः तवर्गः, यः सकारः, यश्च मकारः, तस्य तत्र इतसंज्ञा न भवति इति न विभक्तौ तु स्मः इति अस्माभिः शब्दाधिकारे पठितम्, एवं खलु। अतः भवथः इति रूपं सिद्धं भवति। अग्रे कथयति भवथेति, मूले पश्यन्तु, भवथ इति खलु उक्तम्। कथयति मध्यमपुरुषबहुवचने थादेशे शपिगुणे अवादेशे रूपम्, अर्थात् तिप्तश्चीत्यनेन था कर्तरि शपु सार्वधातुकार्धधातुकयोः एचोयवायवः। भवथ इति रूपं सिद्धं भवति। तत्र थ इत्येव प्रत्ययः। समीचीनम्।
ततः उत्तमपुरुष एकवचने अपि शपिगुणे अवादेशे भवमि इति स्थिते इति। अत्रापि तदेव मिप् प्रत्ययः भवति, विकरणप्रत्ययः शप् भवति, गुणः भवति, अवादेशः भवति, भवामि इति लभ्यते। रूपं तु साधनीयं भवामि। अतः कथं वा वकारोत्तरवर्तीयः अकारः तस्य दीर्घः स्यात् इति चेत् तत्र उच्यते सूत्रम् अतो दीर्घो यञ् इति। तत्र अतः इति एकं पदं भवति, दीर्घः इति द्वितीयं पदं भवति, यञ् इति च तृतीयं पदं भवति। एवं किल? तत्र अतः इति अस्ति खलु, तत्र पञ्चमी विभक्तिः भवति नैव, अदन्तस्य अङ्गस्य नैव, षष्ठी विभक्तिः भवति। षष्ठीविभक्तेः एकवचनं भवति। दीर्घः इति प्रथमान्तं भवति, यञ् इति तु सप्तम्यन्तं तत्र भवति। व्याख्याता कथयति अङ्गस्य इत्यधिकृतम् अता विशेष्यते। अङ्गाधिकारे इदं सूत्रं वर्तते अतः। अग्रे कथयति तदन्तविधिः, तदन्तविधिश्चात्र भवति, नाम अदन्तस्य अङ्गस्य इति अर्थः अत्र लब्धो भविष्यति अथवा लब्धो भवति। कथयति तुरुस्तुषम्यमः सार्वधातुके इति एकं सूत्रं वर्तते। इत्यतः सार्वधातुके इत्यनुवृत्तं यञा विशेष्यते। सम्यक्। तदादिविधिः, अतः तत्र तदादिविधिर्जायते। तदाह अदन्तस्येत्यादिना। सूत्रार्थः अवलोक्यताम्। अदन्तस्य अङ्गस्य दीर्घः स्यात् यञादौ सार्वधातुके परे। इत्यस्ति। सम्यक्। अतः तत्र अयं सूत्रार्थः लभ्यते। भवामि, अतः अदन्तमङ्गं किं? भव। पश्यन्तु, तत्र अस्माभिः पठितं खलु, यस्मात् प्रत्ययविधिस्तदादिप्रत्ययङ्गं, तत्र तदादिग्रहणसामर्थ्यात् विकरणविशिष्टस्यापि अङ्गत्वं भवति। अतः अत्र ञयादिसार्वधातुकत्वं परतः यदि लब्धव्यं तर्हि तत्र विकरणसहितस्य अङ्गसंज्ञा वक्तव्या। विकरणसहितः भागः च भव इति भवति। अतः तदेव अदन्तम् अङ्गं तद्वर्तते, तस्य दीर्घः भवति, तत् षष्ठीश्रवणात् अन्त्यस्य एव भवति। ञयादिः सार्वधातुकः परतः मिप् अस्ति एव, तत्र मकारः ञै प्रत्याहारे अन्तर्भवति, अतः अस्य दीर्घो भवति। भवामि इति सिद्धं भवति। अत्र कश्चन विचारः तदेव तदादि विकरण प्रत्ययसहितस्य सन्दर्भे वर्तते, व्याख्यात्र क्रियमाणः, तं वयम् अग्रे द्रक्ष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिपं तोष्टूयमानोऽप्यगुणो विभुर्विजयते धरां
पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च बुहादिप्रकरणस्य अस्य अस्माकं क्रमे अयम् अष्टमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।